जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 4 श्लोक नंबर 1। अथ चतुर्थः सर्गः। सनिर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनूमान् कपिसत्तमः अद्वारेण महावीर्यः प्राकारमवपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेऽथ पादं सव्यं च शत्रूणां सतु मूर्धनि प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितम् ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्यघोषपुरस्कृतैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरी रम्या बभासे द्यौरिवाम्बुदैः प्रज्ज्वाल तदा लङ्का रक्षो गणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थे चरन् श्रीमान् ददर्श च ननन्द च भवनाद्भवनं गच्छन् ददर्श कपिकुञ्जरः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरं गीतं प्रस्थानस्वरभूषितम् स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्चीनिनदं नूपुराणाञ्च निस्वनम् सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश्च स्फेडितांश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु धानान् ददर्श सः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो गणं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तथा कूटमुद्गरपाणिंश्च दण्डायुधधरानपि एकाक्षानेकवर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः भजिनः पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव
पट्टिशाशनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः स्रग्विणस्पनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिनश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं तदर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिकाभिः समावृतम् प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपणिभं दिव्यं दिव्यनादविनादितम् वाजिह्वेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्याणैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रणिचयोपमैः भूषितैरुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातुधानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश गृहं कपिः स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं परार्ध्यकालागुरुचन्दनार्हं स रावणान्तःपुरमाविवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।